अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। निर्वाचन तत्परेषु प्रदेशेषु तीव्रतरः जायमानः प्रचारः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कुर्यात् पुदुचेरी इत्यत्र मार्गीय जनसभाम्। अपरत्र अमित शाहः असम राज्ये कुर्यात् हुंकारपरं प्रबल प्रचारम्। संसदि ऐषमः जनविश्वासपरं प्रावधान संशोधन विधेयकं जातम् अभ्युपगतम्। प्रधानमन्त्रिणा प्रोक्तं नागरिकाणां शक्तीकरणदिशि महीयान् पदक्षेपः एषः। निर्वाचनायोगेन राष्ट्रियान्वीक्षणाभिकरणाय समर्पितं मालदा प्रकरणगतम् अन्वीक्षणकार्यम्। राष्ट्रियान्वीक्षणाभिकरणदलम् अद्य प्राप्तं स्यात् पश्चिमबंगालराज्ये। प्रकरणमाधृत्य उच्चतमन्यायालयेन ममता प्रशासनमासीत् भर्त्सितम्। ईरान देशेन सह वर्धमाने सैन्य संघर्षक्रमे संयुक्तराज्य अमेरिकीय सेना प्रमुखः जनरल रैंडी जॉर्ज इत्यसौ स्वपदात् निस्सारितः जातः। रक्षामन्त्री पीट हेग्सेथ इत्यसौ प्रदत्तवान् सम्बद्धम् आदेशम्। अथ गुड फ्राइडे इत्याख्यः क्राइस्ट मतावलम्बिनां विशेषावसरः अद्य। निखिले अपि जगति चर्च इत्येतेषु स्थलेषु जायते विशेष प्रार्थना सभा समायोजनम्। जीसस क्राइस्ट इत्येतस्य बलिदान संस्मारकमस्ति दिनमेतत्। साम्प्रतं वार्ताः विस्तृतीकृताः। संसदि ऐषमः जनविश्वासपरं प्रावधान संशोधन विधेयकम् अभ्युपगतं जातमस्ति। प्रधानमन्त्रिणा तावत् एतदालक्ष्य प्रोक्तं यत् नागरिकाणां शक्तीकरणदिशि वस्तुतः एषः महीयान् पदक्षेपः संवृत्तः अस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी एप्रिल मासस्य 23 दिनाङ्के नियतं विधानसभा निर्वाचनमालक्ष्य अद्य पुदुचेरी केन्द्रशासितप्रदेशं गच्छेत्। एतदवसरे असौ एकस्मिन् मार्गीय प्रदर्शने प्रतिभागिताम् अपि कुर्यात्। अथ प्रधानमन्त्री तत्र स्वदलस्य समर्थकान् मिलेत्। निर्वाचनपरम् उत्साहम् अतोपि संवर्धयेत् च। विधानसभा निर्वाचनानि आलक्ष्य राजनीतिकदलैः स्वसमस्तशक्तिः प्रयुज्यते। एतस्मिन् क्रमे केन्द्रीय गृहमन्त्री अमित शाहः अद्य असमराज्यं प्रति गच्छेत्। तत्र असौ तिस्रः जनसभाः सम्बोधयेत्। गृहमन्त्रिणः प्रथमा जनसभा गोलकगञ्ज विधानसभायाः रतियादाः स्थाने, ततः द्वितीया जनसभा दुधनोई विधानसभायाः गोलपारा स्थाने, तृतीया अन्तिमा च जनसभा पलासबाड़ी विधानसभायाः छायागांव स्थाने नियता अस्ति। अतः प्राग् भाजपा इत्येतस्य दलस्य वरिष्ठनेता अमित शाहः पश्चिमबंगालराज्यस्य यात्रावसरे भवानीपुरे जनसभां सम्बोधितवान्। तेन राज्यस्य मुख्यमन्त्रिपदासीना तृणमूल कांग्रेस इत्येतस्य दलस्य प्रमुखा ममता बनर्जी इत्यसौ व्यङ्ग्यवचोभिः आक्षिप्ता। अमित शाहः अभाषत यत् सर्वत्र ममता प्रशासनं परिवर्तताम् इति एक एव ध्वनिः श्रूयते। तृणमूल कांग्रेस इत्येतस्य दलस्य कार्यकर्तॄणां तथा कथितातङ्कात् समस्तं पश्चिमबंगालराज्यम् आहतम् इत्यपि अमित शाहेन तत्र साक्षेपं निरूपितम्। निर्वाचनायोगेन राष्ट्रियान्वीक्षणाभिकरणाय समर्पितं मालदा प्रकरणगतम् अन्वीक्षणकार्यम्। तावत् राष्ट्रियान्वीक्षणाभिकरणदलम् अद्य पश्चिमबंगालराज्ये अपि प्राप्तं स्यात्। वस्तुतः प्रकरणम् एतदाधृत्य उच्चतमन्यायालयेन ममता प्रशासनं प्रबलतया भर्त्सितम् आसीत्। मालदा नगरीय घटनाक्रमम् अभिलक्ष्य उच्चतमन्यायालयस्य भर्त्सनात् परं पश्चिमबंगालराज्ये मुख्यमन्त्रिपदासीना ममता बनर्जी इत्यसौ शान्तिसन्धारणार्थं जनान् न्यवेदयत्। मुर्शिदाबाद जनपदस्य सागरदीघी ग्रामे तावत् तया उक्तं यत् कस्यचित् कस्मिंश्चिदपि प्रलोभने न आगच्छतु जनाः, अथ आन्दोलनं च शान्तिपूर्णरीत्या कुर्वन्तु इति। तया जनाः न्यायाधिकारिणाम् अवरोधनम् आवरणं च न विधातुमपि जनाः अभ्यर्थिताः। तया विशिष्य उक्तं यत् विधिव्यवस्थायाः परिपालनविरहे केन्द्रप्रशासनस्य अभिकरणानि कठोरकार्यजातं सम्पादयितुम् अर्हन्ति। अतः आन्दोलनकर्तृभिः सावधानैः एव भाव्यम् इति। किन्तु मने राखबेन लड़ाईटा आमादेर शांतिपूर्णभावे करते हबे। আর আমি থাকতে জেনে রাখবেন, আমি তো বলেছি আপনাদের
আপনাদের কাউকে আমি বের করতে দেবো না, কাউকে ডিটেনশন ক্যাম্পে যেতে হবে না, কিন্তু আপনারা নিজেরা যদি আইন হাতে তুলে নেন, সিবিআই গ্রেপ্তার করবে আপনাকে ইলেকশনের আগে, এনআইএ গ্রেপ্তার করবে। रक्षामंत्री राजनाथ सिंह केरलम् इत्यस्य तिरुवनन्तपुरम् इत्यत्र सैनिकसम्मानसम्मेलनपरं समारोहं सम्बोधितवान्। तत्र असौ पश्चिमेशिया सङ्घर्षमालक्ष्य विपक्षस्य भर्त्सनां विहितवान्। असौ एतदपि उक्तवान् यत् केचन जनाः पश्चिमेशिया सङ्घर्षमालक्ष्य विविधप्रकारिकाः भ्रामकसूचनाः केवलाः प्रसारयन्तः सन्ति इति। तदनुसारेण विपक्षिदलानि एतस्मिन् काले देशहितं न निध्याय वृथा राजनीतिं कुर्वन्ति इत्येव समग्रतः प्रतिभाति। संयुक्त राज्य अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ स्वके विशिष्टे वक्तव्ये ह्यः न्यरूपयत् यत् 32 दिवसीयात् संयुक्त राज्य अमेरिका देशस्य सैन्याभियानात् परम् इदानीम् ईरानदेशः यथार्थतः सङ्कटस्वरूपतां न भजमानः इति। असौ सतर्जनम् अभाषत यत् यदि ईरानदेशः होर्मुज़ स्ट्रेट् इति पुनः जलपोतार्थं न उद्घाटयति तर्हि असौ ईरानदेशस्य परमाणुसंयन्त्रेषु आक्रमणं कुर्यात्। असौ सबलं प्रत्यपादयत् यत् संयुक्त राज्य अमेरिका देशेन ईरानदेशस्य नौसैन्यशक्तिः वायुसैन्यशक्तिश्च भृशं विनष्टे स्तः। तेन अभिहितं यत् संयुक्त राज्य अमेरिका देशेन ईरानदेशस्य बैलिस्टिक् इति प्रक्षेप्यास्त्राणि परमाणुकार्यक्रमाः च क्षतिग्रस्तानि विहितानि सन्ति। तावदसौ सङ्घर्षविरामप्रसङ्गे न किमपि तत्त्वतः निर्दिष्टवान्, परम् एतद्दिशि असौ इङ्गितवान् यत् संयुक्त राज्य अमेरिका देशः ऊर्जातैलसम्बद्धलक्ष्येषु आक्रमणं निरन्तरं कर्तुं प्रभवति। वस्तुतः ट्रम्प इत्यस्य सम्बोधनमेतत् संयुक्त राज्य अमेरिका देशस्य जनेभ्यः आश्वासनं प्रदातुं प्रयत्नः आसीत् ये सङ्घर्षयुद्धकारणात् आर्थिकबाध्यतया इन्धनस्य च मूल्यवृद्ध्या चिन्तातुराः आलक्ष्यमाणाः सन्ति। There's no deal. We are going to hit each and every one of their electric generating plants very hard and probably simultaneously. We have not hit their oil, even though that's the easiest target of all, because it would not give them even a small chance of survival or rebuilding. But we could hit it and it would be gone, and there's not a thing they could do about it. They have no anti-aircraft equipment. Their radar is 100% annihilated. We are unstoppable as a military force. संयुक्त राज्य अमेरिका देशस्य अन्तरिक्षसम्बद्धया नासा इति प्रसिद्धसंस्थया नवीना उपलब्धिः ह्यः अर्जिता। एतया आर्टेमिस् 2 इत्याख्यं विशेषाभियानं सफलतया प्रवर्तितमस्ति। भारतीयसमयानुसारं ह्यः प्रातः 4 पूर्वमेव फ्लोरिडानगरस्य केनेडी इत्याख्य अन्तरिक्षकेन्द्रात् अन्तरिक्षप्रक्षेपणप्रणाली सहकृतम् एतदभियानं प्रवर्तितं जातम्। अथ 2070-19-शततमाब्दे अपोलो 17 इत्यस्मात् परं प्रथमवारम् एतत् जातं यदा मानवः पृथिव्याः अधस्थां कक्षाम् उल्लङ्घ्य चन्द्रस्य समीपं गन्तुम् उद्यतः जातः। अवधेयास्पदमस्ति यत् एतस्य अभियानस्य अन्तर्गतं 4 अन्तरिक्षयात्रिणः चन्द्रस्य परिक्रमणं विधाय ततः सकुशलं पृथिव्यां प्रत्यागमिष्यन्ति। वस्तुतः अभियानमेतदाहत्य 10 दिवसात्मकमस्ति। शिक्षा संस्काराः च समाजे विशिष्य प्रसृताः स्युः। एतस्यां दिशि राजधान्यां नवदिल्ल्यां ह्यः महत्त्वाधायि योजना प्रवर्तिता जाता। वस्तुतः विद्याभारत्याः दिल्लीप्रान्तेन विद्याभारती भवनविशेषस्य लोकार्पणपरः समारोहः ह्यः आयोजितः। एतदवसरे केन्द्रीयमन्त्री धर्मेन्द्रप्रधानः मुख्यातिथित्वेन सम्मिलितः जातः। तत्र असौ पदक्षेपविशेषमेतं शिक्षाक्षेत्रे महत्त्वाधायिक्रमत्वेन प्रतिपादितवान्। की धरोहर बड़ा विशाल है, जिसकी जड़ अत्यंत गहरा है, जिसकी कंधे पे विश्व कल्याण की दायित्व है, जिसको हम भारतीय विचार प्रवाही मानते हैं। और उस भारतीय विचार प्रवाह को पिछले कई दशकों में आज़ादी के उपरांत सही प्रोस्पेक्टिव में, सही दृष्टिकोण में विद्या भारती ने समाज के सामने रखते आए हुआ है। विद्याभारती इत्याख्या संस्था एप्रिल मासस्य 3 दिनाङ्कतः नाम अद्य प्रभृति 6 दिनाङ्कं यावत् राजधान्यां नवदिल्ल्यां साधारणसभायाः आयोजनं विधातुं सिद्धा अस्ति। साधारणसभायां एतस्यां देशस्य नैकशिक्षाविदः सम्मिलिताः भवेयुः। समायोक्ष्यमाणे एतस्मिन् उपवेशने विशेषतः कृत्रिमबुद्धिमत्तायाः उपयोगपुरस्सरं बालेभ्यः प्रदीयमानां शिक्षाम् अङ्गीकृत्य अपि विमर्शविशेषः जायते। तावत् विद्याभारत्याः अखिल भारतीय महामन्त्री देशराज शर्मा संसूचितवान् यत् राष्ट्रियशिक्षानीतिः विकसितभारतस्य निर्माणार्थम् आधारभूतां भूमिकां निभालयेत् इति। अपनी परंपराओं के साथ
इस तकनीक, विज्ञान, टेक्नोलॉजी और डिजिटलाइजेशन को साथ मिलाकर शिक्षा के अंदर आगे बढ़ने का प्रयास कर रही है। दिल्ली की 3 तारीख से प्रारंभ होने वाली साधारण सभा इन सारे प्रश्नों पर विचार करेगी। देश के शेष बचे हुए जिलों के अंदर कार्य कैसे पहुंचे, इसका निर्णय करेगी। इस डिजिटल युग के अंदर रोबोट के माध्यम से, एआई के माध्यम से शिक्षा की नैतिकता को बचाकर कैसे आगे बढ़ा जाए, ऐसा विद्या भारती की साधारण सभा जिसमें देश भर के शिक्षाविद उपस्थित हो रहे हैं। गुड फ्राइडे इत्याख्यः क्राइस्ट मतावलम्बिनां विशेषावसरः अद्य अस्ति। तावत् निखिले अपि जगति चर्च इत्येतेषु पूजनस्थलेषु विशेषप्रार्थनासभा समायोजनं जायते। जीसस् क्राइस्ट इत्येतस्य बलिदानसंस्मारकं वस्तुतः एतद् दिनमस्ति इति अवधातव्यतथ्यम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।